योनिस्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गदीशार्ञी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्ष्यः खगेन्द्र ऋत्व्यग्रो वसन्तः कल्पपादपः दातृश्रेष्ठः कामधेनुरार्तिघ्र्याग्नः सुहृत्तमः चिन्तामणिर्गुरुश्रेष्ठो माता हिततमः पिता सिंहो मृगेन्द्रो नागेन्द्रो वासुकिर्नृवरो नृपः वर्णेशो ब्राह्मणश्चेतः करणाग्र्यं नमो नमः इत्येतद्वासुदेवस्य विष्णोर्नाम सहस्रकम् ओं नमो नारायणाय ओं नमो भगवते वासुदेवाय योनिस्वयं